ஸ்ரீபாதுகாசகஸ்ரம் முக்தா பத்ததிः தொடர்கிறது. ஸ்ரீமான் வேங்கடநாதார்யः கவிதார்க்கிககேசரி வேதாந்தாச்சார்யவர்யோ மே சந்நிதத்தாம் சதா ஹ்ருதி. परिष्कृता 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 मौक्तिकरश्मिजालैः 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 पदस्य गोप्त्री पदस्य गोप्त्री पदस्य गोप्त्री भवती मुरारेः भवती मुरारेः भवती मुरारेः भवत्यनेकोर्मी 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 समाकुलानां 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 पुंसां तमः सागर पुंसां तमः सागर पुंसां तमः सागर पोतपात्री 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 रङ्गेशपाद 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 प्रतिपन्नभोगां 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 रत्नानुविद्धैः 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 महितां शिरोभिः महितां शिरोभिः महितां शिरोभिः मुक्तावधातां मुक्तावदातां मुक्तावदातां मणिपादुके त्वां मणिपादुके त्वां मणिपादुके त्वां मूर्तिं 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 भुजङ्गाधिपतेः प्रतीमः भुजङ्गाधिपतेः प्रतीमः भुजङ्गाधिपतेः प्रतीमः मुकुन्दपादावनी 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 मौक्तिकैस्ते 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 ज्योत्स्नामयं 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 विश्वमिदं दिवापि विश्वमिदं दिवापि विश्वमिदं दिवापि वैमानिकानां न वैमानिकानां न वैमानिकानां न भजन्ति येन भजन्ति येन भजन्ति येन व्याकोचतां व्याकोचतां व्याकोचताम् अञ्जलिपद्मकोशाः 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 समाश्रितानां समाश्रितानां समाश्रितानाम् अनघां विशुद्धिम् अनघां विशुद्धिम् अनघां विशुद्धिं त्रासव्यपायं च त्रासव्यपायं च त्रासव्यपायं च वितन्वती त्वं वितन्वती त्वं वितन्वती त्वं सायुज्यमापादयसि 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 स्वकीयैः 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 मुक्तापलैः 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 माधवपादुके नः माधवपादुके नः माधवपादुके नः अवैमि पादावनी अवैमि पादावनी
अवैमि पादावनी मौक्तिकानां मौक्तिकानां कीर्णामुदग्रैः कीर्णामुदग्रैः किरणप्ररोहैः किरणप्ररोहैः यात्रोत्सवार्थं यात्रोत्सवार्थं विहितां मुरारेः विहितां मुरारेः अभङ्गुराम् अभङ्गुराम् अङ्गुरपालिकां त्वाम् अङ्गुरपालिकां त्वां शिवत्वहेतुं सकलस्य जन्तोः श्रोतो विशेषैः शुभगामसङ्ख्यैः मुक्तामयूकैः मुक्तामयूखैः सुरसिन्धुमन्यां पुष्णासि रङ्गेश्वरपादुके त्वम् रङ्गेश्वरपादुके त्वं रङ्गेशयानस्य पदावनि त्वाम् लावण्यसिन्धोः सविधे निषण्णाम् परिस्फुरत् मौक्तिकजालदृश्याम् प्रसूतिभिन्नाम् प्रतियन्ति सूक्तिम् अवैमि रङ्गेश्वरपादरक्षे मुक्ताफलानि त्वयि निस्तुलानि तेनैव कल्पान्तर तारकानाम् उक्तानि बीजानि जगद्विधात्रा विक्रम्यमाणमभवत् क्षणमन्तरिक्षं मायाविना भगवता
मायाविना भगवता मणिपादरक्षे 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 व्योमाभगा विपुल व्योमाभगा विपुल व्योमाभगा विपुल बुद्बुददर्शनीयैः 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 मुक्ताफलैस्तव शुभैः मुक्ताफलैस्तव शुभैः मुक्ताफलैस्तव शुभैः पुनरुक्ततारम् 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 लक्ष्मीविहाररसिकेन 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 पदावनित्वम् पदावनित्वं पदावनित्वं रक्षाविधौ भगवता रक्षाविधौ भगवता रक्षाविधौ भगवता जगतो नियुक्ता जगतो नियुक्ता जगतो नियुक्ता सत्वं तदर्हमिव सत्वं तदर्हमिव सत्वं तदर्हमिव दर्शयसि प्रभूतम् दर्शयसि प्रभूतं दर्शयसि प्रभूतं मुक्तामयूखनिकरेण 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 विसृत्वरेण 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 कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।